ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनन्येवशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यन् ओं नमः शिवाय। ओं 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 श्री गुरुभ्यो नमः। मुगिलचर्लवेणुगोपालदत्तात्रेय नमः। ओं शामं जां ऐं ओं रां दों त्रं गणं ओं नमः शिवाय वेणुदत्तात्रेय नमः। ओं ऐं द्रौ ब्रौं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः। ओं ह्रीं रां ह्रीं रां विष्णुशक्तये नमः। ओं कमलाल श्रीमेरुचक्रमा नमः। ओं श्रीमात्रे नमः। ओं नमः शिवाय। ओं नमः शिवाय। नमः शिवाय। नमः शिवाय। नमः शिवाय। ఈ గంగాధర స్తోత్రం. क्षीराम्भोनिधिमन्दनोद्भवविशात् सन्दह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया आलाहलाख्यं विषं निश्शङ्कं निजलीलया कबलयन् लोकान् ररक्षादरा दातत्राणपरायणः स भगवान् गंगाधरो मे गतिः। क्षीरं स्वादुनिपीयमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन भिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। मृत्युं वक्षसि ताडयन् निजपदाध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिर्गत्य यः नेत्राम्बोजसमर्पणेन हरये अभीष्टं रदाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। ओढुं द्रोणजयद्रदाधिरधिकै सैन्यं महत्कौरवं दृष्ट्वा कृष्ण यसहायवन्तमपि तं भीतं प्रपन्नात्तिह पार्धं रक्षितवानमोघविषयम् दिव्यास्त्रमुद्बोधयन् आर्तत्राणपरायणं परायणः स भगवान् गंगाधरो मे गतिः। बालं चैव कुलोद्भवं स्वज्ञातिपक्षाकुलं छेद्यान्तं तव मूर्ध्निपुष्पनिचयं दातुं समुद्यत्करं दृष्टानम्य वीरेञ्चेरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। तन्त्रस्तेषु पुरासुरासुरभयादिन्द्रादिबृंदारके अश्वारूढो धरणीरथं श्रुतियहयं कृत्वा मुरारिं शरं रक्षान्यः कृपया समस्तविबुधान् जित्वा पुरारीं क्षणाम् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। रौतस्मात्तपदे पराङ्मुखमपि प्रोद्यन्महापातकम् विश्वाधीशमपत्यमेव गतिरित्यालापवन्तं सकृत् रक्षान्यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। गाङ्गं वेगममाप्यमान्यविबुधैः ओढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले आरुण्यादवनीतले सुरनदी मापूरयत्पावनीम् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। इति श्रीमदप्पय दीक्षितविरचितं श्रीगंगाधरस्तोत्रं सम्पूर्णम्।
ॐ नमः शिवाय। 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 श्री चंद्रमौळीश स्तोत्रम्। ओंकार जप परतनाम ओंकारार्धमुदार्धगृह्णानम् ओजः प्रदं न तेभ्यस्तम् अहं प्रणमामि चन्द्रमौळीशम् नम्रसुरासुरनिकरं नलिनाहङ्कारहारिपदयुगलं नमदिष्टादानधीरं सततं प्रणमामि चन्द्रमौळीशम् मननाद्यत्पदयोः खलु महतीं सिद्धिं जवात् प्रपद्यन्ते मदेतरलक्ष्मी प्रथमनिशं प्रणमामि चन्द्रमौळीशम् स्थितिकान्तमेन्दुदिनकरसुचिलोचनमम्बुजाक्ष विधिसेव्यम् नतमतिदानधुरीणं सततं प्रणमामि चन्द्रमौळीशम् वाचो विनिवर्तन्ते यस्यादप्राप्य सख हृदैवेति गीयन्ते श्रुतिततिभिस्तमहं प्रणमामि चन्द्रमौळीशम् यच्छन्ति यत्पदम्बुजभक्ताः कुतुत्कात्वभक्तेभ्यः सर्वानपि पुरुषार्थांस्तमहं प्रणमामि चन्द्रमौळीशम् पञ्चाक्षरमन्वन्नीरादौ क्लुप्तां स्तुतिं पठन्नेनां प्राप्य दृढां शिवभक्तिं भुक्त्वा भोगाल्लभेत मुक्तिमपि इति श्री सच्चिदानंद शिवाभिनव नृसिंहभारती स्वामिभिः विरचितं श्री चन्द्रमौळीश स्तोत्रं सम्पूर्णं। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।